श्रीदेव्युवाच भगवान् देवदेवेश सर्वज्ञत्रिपुरान्तक प्राप्ते कलियुगे घोरे महाभूतैः समावृते महाव्याधि महाव्याळ घोरराजैः समावृते दुःस्वप्नशोक संतापैः दुर्विनीतैः समावृते स्वधर्मविरते मार्गे प्रवृत्ते हृदि सर्वदा तेषां सिद्धिं च मुक्तिं च त्वं मे ब्रूहि वृषध्वज। श्रीईश्वर उवाच शृणु देवी महाभागे सर्वकल्याणकारिणे महाशास्तुश्च देवेशी कवचं पुण्यवर्धनम् अग्निस्तम्भजलस्तम्भ सेनास्तम्भविधायकम् महाभूतप्रशमनम् महाव्याधिनिवारणम् महाज्ञानप्रदं पुण्यम् विशेषात् कलितापहम् सर्वरक्षोत्तमं पुंसाम् आयुरारोग्यवर्धनम् किमतो बहुनोक्तेन यं यं कामयते द्विजः तं तमाप्नोत्यसन्देहः महाशास्तुः प्रसादनात् कवचस्य ऋषिर्ब्रह्मा गायत्री छन्द उच्यते देवता महाशास्ता देवो हरिहरात्मजः षडङ्गमाचरेत् भक्त्या मात्रया जातियुक्तया ध्यानमस्य प्रवक्ष्यामि शृणुष्वावहिता प्रिये। अस्य श्रीमहाशास्तु कवच महामन्त्रस्य ब्रह्मा ऋषिः गायत्रीश्छन्दः महाशास्ता देवता ह्रां बीजं ह्रीं शक्तिः ह्लूं कीलकं श्रीमहाशास्तुः प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् तेजोमण्डलमव्यघं त्रिनयनं दिव्याम्बरालङ्कृतं देवं पुष्पसरेक्षुकार्मुकलसन्माणिक्यपात्राभयं बिभ्राणं करपङ्कजैमदगजस्कन्धादिरूढं विभुं शास्तारं शरणं भजामि सततं त्रैलोक्यसम्मोहनम्